दशकम् 18 जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः समेन नाम तद्दोष व्यतितमतिः स राजवर्यः त्वत्पादे निहितमनावनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैः उपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरोत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दा वचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् कलजनभीरुकैर्मुनीन्द्रैः तन्मात्र चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमतितातदोरुदण्डात् दोर्दण्डे परिमतिते त्वमाविरासीः विख्यात पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनार्त्य कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समामकार्षेः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीनि अभिलषितानि यानि तानि स्वच्छन्दं सुरभितनून्मधुदुहस्त्वम् आत्मानं यजति मकैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालु शतमकयेत्यनीचवेषः हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुम् ऐक्षता स्वयं स्वं तद्धत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।